दशगम् अञ्ज् व्यक्त्या व्यक्तमिदं न किञ्चित् अभवत् प्राक् प्राकृदप्रत्यये मायां गुणसाम्यरुद्ध त्वय्या कदायां लयं नो ददामृतं च समभूत् नाग्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यदा किल परानन्दप्रकाशात्मना कालः कर्म च जीवनिवह विश्वं च कार्यं विभो शिल्लीलारदि मेयुषि त्वयि तथा निर्लीनता मायुः तेषां नैव बधन्यसत्त्वमयि भोः शक्त्यात्मनादिष्टताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत्सम्भवः एवं सत्विपरार्थकालविगधौ यीशां सिसृक्षात्मिकां पिप्राणे त्वयि सुक्षुभेतृभुवनी भावाय माया स्वयं माया स्वभावो बिच प्रादुर्भूय गुणां विकास्य विदतु तस्या सह सहय क्रियां माया सन्निहिदो प्रविष्ठ बबुष साची दिगीतो बवान वेदैस्तां प्रतिबिम्बतो विविसिवान जीवो बिनैवा परह कालादिप्रतिबोधितादभवत सञ्जो संजोदिदासस्वयं मायासखलु बुद्धि तत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मगोऽपि च महान् सत्त्वप्रधानस्वयं जीवेस्मिन् खलु निर्विकल्पमगमिति उद्बोधनिष्पादकः चक्रेस्मिन् स विकल्पबोधम् अघं तत्त्वं मगान् कल्वसौ सम्भुष्टं त्रिगुणैस्तमोदिबकुलं विष्णो भवत्प्रेरणा सोऽहं च आसाद्यवैकारिको भूयस्त सैजसतामसौ इति भवान् आद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृध दिशा बादाकभाष्यद्विनो भग्नीन्द्राच्युतमित्रकान् वितुभिति श्रीरुद्रशारीरकान् भुवन् मानसबुद्ध्यसङ्कृधि चित्ताक्यवृद्ध्यन्वितं तच्चान्दःकरणं बिबोधव बलात् सत्त्वांस एवासृजत् जादस्थैजसदो दसेन्द्रियगणगतत्तामसांसात्पुनः तन्मात्रं नभसो मरुत्पुरपते सप्तो सप् काव्योमतदः विपो स्पर्शं तथो मारुतं तस्मातरूपमतो महोदसरसं तोयं सकन्दं महीम् एवं माधवपूर्वपूर्वकलनात् आद्यान्धधर्मान्वितं बोधक्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् ये धे भूदगणास्तेन्द्रियगणा देवाच्च सा जादापृथं नो से गुर्भुवनाण्डनिर्मितिविधौ देवैरभीमिस्तथा त्वं नानाविधसुक्तिभिर्नुदगुणः तत्वान्यमुन्याभि श्रेष्ठा कटयन् ऐरण्यमण्डं व्यताः अण्डं तत् खलु पूर्वसृष्ठसलिले अधिष्ठत्सहस्रं समाह निर्विन्दन्न कृदा च दुर्दश जगत् रूपं विराडाह्वयम् साहस्रैकरपादमूर्तनिवहैः निःशेषजीवात्मको निर्बाधोऽसि मरुत्पुरा दिबसमाम् त्रायस्व सर्वामयात् नारायणगिलगुरो भगवन्नमस्ते